विधातु विधातु सकल कला कलाप पराकाष्ठा स्वरूपस्य असीम हिमालयस्य उत्तंग श्रृंग समारुह्य त्रिशाजुषा समीक्षामहे तदस्माकं संस्कृतम् अयि विविध विज्ञान वितान ब्रह्मांड प्रचंड मारतंड स्वरूपाः अध्यक्ष महाभागाः विविध विद्या प्रकाश प्रकाशित दिगंत विख्याताः धर्म धूरीणाः न्यायमूर्तयः मान्याः निर्णायक महाभागाः सम्मुखे उपविष्टाः विद्वत्तल्लजाः ये च ते सर्वे अस्माभिः स्वयं वन्द्याः पृष्ठे उपविष्टाः उत्तमोत्तमाः पीपटिशवः साम्प्रतं भवतां पुरस्तात् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इत्यमुं विषयम् अधिकृत्य यथामतीचि कथयिष्यामि। भारतस्य प्रतिष्ठायां संस्कृतं मूलभूतं कारणमस्ति। संस्कृतमस्ति चेत् सर्वमस्ति। कथमिति यद्यपि मूलमस्माभिः संरक्ष्यते चेत् सर्वं संरक्षितं भविष्यति इत्युक्ते मूले छिन्ने कुतः पादपस्य रक्षणम् इत्युक्तत्वात् यदि मूलमेव संरक्षितं नास्ति चेत् पादपस्य का वा स्थितिः भवितुमर्हति इति वयं कल्पयितुं न शक्नुमः। अस्माकं संस्कृतिः अस्माकं मूलभूताधारमस्ति। संस्कृतस्यापि मूलभूतत्वेन वेदाः प्रमाणं। वेदानां संरक्षणम् इदानीं किं क्रियते वा अस्माभिः? न क्रियते खलु। वेदानां संरक्षणं न क्रियते। वेदानां संरक्षणेन अस्माकं भारतीयानां या संस्कृतिः सा संस्कृतिः संरक्षिता भविष्यति। अतः मूलमस्माभिः संरक्षणीयं। भवन्तः जानन्ति एव एकस्मिन् समये अस्माकं भारतवर्षं विश्वगुरुः इत्यस्मिन् पदे आरूढः आसीत्। कथमस्माभिः भारतस्य विश्वगुरुत्वं सम्पादितम्? अद्यत्वे भारतस्य विश्वगुरुत्वं नष्टीकृतम् इत्यस्मिन् विषये विचारणा कर्तव्या स्यात् कदाचित्। वैदेशिकाः भारतवर्षम् आयान्ति स्म, अध्ययनं कुर्वन्ति स्म, उपकृताः भवन्ति स्म, संस्कृतस्य महिमा मण्डनं कुर्वन्ति स्म। अद्यत्वे कीदृशी स्थितिः जायमाना वर्तते। अस्माभिः पाश्चात्यानाम् अनुसरणं क्रियमाणमस्ति। भवन्तः जानन्ति एव तद्दिनं दूरं नास्ति यस्मिन् समये विदेशात् जनाः आगमिष्यन्ति भारतीयानां कृते संस्कृतं पाठयिष्यन्ति। तद्दिनं दूरं नास्ति। तद्दिनं यद्यपि वयं द्रष्टुं न वाञ्छामः चेत् अस्माभिः स्वकीया संस्कृतिः संरक्षणीया। भवन्तः जानन्ति, भवन्तः इस्रायेल् देशं पश्यन्तु। मान्याः, इस्रायेल् देशम् अस्माकं भारतवर्षस्य अस्माकं हिमाचलप्रदेशस्य अर्धभागः यावत् अस्ति तावानपि तस्य देशस्य सम्पूर्णं क्षेत्रफलं नास्ति। परञ्च तत्र यदा आक्रमणकारिणः आक्रमणं कृतवन्तः, तस्य देशस्य हननं कृतवन्तः, हिब्रू नाम्ना तस्य देशस्य भाषा आसीत्। सा भाषा तैः सम्पूर्णतया नष्टीकृता। अनन्तरं यदा ते स्वतन्त्राः परतन्त्राः अभूत्, तैः सर्वप्रथमं किं कृतं? तैः सर्वप्रथमं स्वस्य भाषायाः पुनरजागरणं कृतं। भाषायाः पुनरजागरणेन सति तेषां विज्ञानम् अभवत्, तेषां विज्ञानं वा भवतु, तेषाम् आध्यात्मिक पद्धतिः वा भवतु, तेषां चिकित्सा पद्धतिः, अर्थात् तैः सम्पूर्णेऽपि देशे हिब्रू भाषायाः प्रचारः कृतः। हिब्रू भाषायाः प्रचारेण सति तेषां संविधानम् अपि हिब्रू भाषायाम्। अतः यद्यपि अस्माकं संस्कृतिः संरक्षिता भविष्यति चेत् अस्माकं सर्वं संरक्षितं भविष्यति। अस्माकं संस्कृते सर्वं निहितमस्ति। अस्माकं सुश्रुतस्य सुश्रुतसंहिता, चरकस्य चरकसंहिता, पाणिनेः व्याकरणशास्त्रं, भरद्वाजस्य भारद्वाज विमानशास्त्रम्, अर्थात् यत् किमपि भवतु तत्र शोधकार्यं केन कृतम् इति प्रश्नः। तत्र शोधकार्यं वैदेशिकैः कृतं, न तु अस्माभिः भारतीयैः। अतः अस्माभिः इदम् अवधानं तत्र देयम्। अस्माभिः इदम् अवधानं तत्र देयम्। किमवधानं तत्र देयम्? शोधाभिधानं तत्र देयम्। शोधाभिधानं तत्र देयम्। अन्ततो गत्वा इदमेव वक्तुम् ईहे, संस्कृतेन सुसम्पन्नं भारतं भारतमुच्यते। संस्कृतेन सुसम्पन्नं भारतं भारतमुच्यते। संस्कृतेन विना देशस्तु केवलम् इंडिया उच्यते। इत्युक्तत्वात् विरम्यते मया।